इदानीं यन्त्रे तावत् कश्चन अवरोधः आगतः आसीत्। तर्हि कृष्णादिशब्देषु लिङ्गस्यापि प्रातिपदिकार्थत्वात् इति पङ्क्तिः। कृष्णादिशब्देषु इति सप्तमी, लिङ्गस्य लिङ्गं प्रातिपदिकार्थः इति। लिङ्गं प्रातिपदिकार्थः कृष्णादिशब्देषु वाचकता सम्बन्धेन तिष्ठति इति पङ्क्तेरभिप्रायः। ज्ञेयं सर्वैर्ध्येयं कृष्णादिशब्देषु लिङ्गरूपं लिङ्गस्वरूपः प्रातिपदिकार्थः कृष्णादिशब्देषु वर्तते इति अध्याहारः कर्तव्यः। कृष्णः श्रीः ज्ञानम् इत्यादिषु शब्देषु लिङ्गं लिङ्गस्वरूप प्रातिपदिकार्थः तत् कृष्णादिशब्देषु वर्तते। केन संबंधेन वर्तते? वाचकता संबंधेन वर्तते। अतः वाचकता संबंधेन कृष्णादिशब्देषु वर्तमानस्य लिङ्गस्य प्रातिपदिकार्थत्वं। तर्हि प्रातिपदिकार्थ कुक्षिप् प्रविष्टं लिङ्गं वर्तते। यदि प्रातिपदिकार्थ कुक्षिप् प्रविष्टं, नागेशः कथयति कि लिङ्गस्य प्रातिपदिकार्थत्वं सिद्धं वाचकता संबंधेन, यतः लिङ्गभूतः अर्थः वाचकता संबंधेन कृष्णादिशब्दे तिष्ठति तस्मात् वाच्यतया लिङ्गस्य प्रातिपदिकार्थत्वं सिद्धम्। यदि लिङ्गस्य प्रातिपदिकार्थत्वं सुतरां सिद्धं तर्हि प्रातिपदिकार्थमात्रेण सूत्रेण प्रथमा सिद्धा। किमर्थं लिङ्गग्रहणम्? अतएव नागेशः कथयति लिङ्गग्रहणम् अनर्थकम्। अत आह दीक्षितः सिद्धान्तकौमुद्यां नीतोपस्थितः प्रातिपदिकार्थः। तर्हि तदर्था शेखरे आगत आदौ दीक्षित मतम आधारीकृत्य नागेशः इदानीं लिखति, स्वकीयं मतं नोपस्थापयति। स्वकीयं मतम् इदानीं वक्ष्यमाणं वर्तते। प्रथमं तावत् पूर्वपक्षतया दीक्षित मतम् उपस्थापयति नीतोपस्थितः प्रातिपदिकार्थः, नैयत्तेन भासमानः अर्थः। यदि लिङ्गं नैयत्तेन भासते तदा पारिभाषिक प्रातिपदिकार्थ कुक्षिप् प्रविष्टः अर्थः। किन्तु यदि एवं विचारः क्रियते, विचारयन्तु भवन्तः, यत् लिङ्गग्रहणं व्यर्थीभूय ज्ञापयति। यदि लिङ्गग्रहणं व्यर्थीभूय ज्ञापयति नीतोपस्थितः प्रातिपदिकार्थः, तादृशं लिङ्गं पुनरपि कुक्षिप् प्रविष्टं। यद् लिङ्गग्रहणं व्यर्थमासीत् तदेव लिङ्गग्रहणं प्रातिपदिकार्थ कुक्षिप् प्रविष्टमस्तेव। तर्हि भक्षितेपि लसुनेन शान्तो व्याधिः लिङ्गग्रहणस्य सर्वथा चारितार्थ्यं नैव आगतम्। अतः दीक्षित मतम् इदानीं तत्र उपस्थाप्य अग्रे तावत् स्वकीयं मतम् उपस्थापयिष्यति आचार्यः। दीक्षित मतस्य अभिप्रायम् इदानीं प्रकटयति, यस्मिन् प्रातिपदिके उच्चारिते यस्यार्थस्य नियमेन उपस्थितिः असौ प्रातिपदिकार्थः इति नीतोपस्थितः प्रातिपदिकार्थः इत्यस्य व्याख्यानं विवरणं नागेशेन इदानीं क्रियते। उच्चारिते प्रातिपदिके अर्थात उच्चरितः शब्दः प्रत्यायकः नानुच्चरितः इति भाष्यम् आधारीकृत्य यदि उच्चार्यमाणः कश्चन शब्दः यावत् न भवति तावत् तेन शब्देन अर्थम् उपस्थापयितुम् अर्थबोधयितुं न तावत् क्षमते। अतः उच्चरितः एव शब्दः अर्थबोधं प्रति प्रत्यायकः। अनुच्चरितः शब्दः अर्थं जनयितुं समर्थो न भवति। अतः उच्चारिते इति विशेषणं तैर्दत्तम्। उच्चार्यमाणः शब्दः उच्चार्यमाणेन शब्देन यस्य अर्थस्य नियमेन उपस्थितिः, नियमेन स्मरणं, नियमेन बोधः। तो उच्चरितेन शब्देन यस्य अर्थस्य उपस्थितिः नैयत्तेन भवति तादृशः नैयत्तेन भासमानः अर्थः प्रातिपदिकार्थः इति दीक्षिताभिप्रायः तावत् नागेशेन इदानीं स्पष्टीकृतः। तत्र यथा कृष्ण शब्दः अहं संघटयामि, नागेशस्य लक्षणम् इदानीं तत्र संघटया। तर्हि कृष्ण शब्दः, कृष्ण शब्देन कृष्ण शब्दस्य उच्चारणं कृतं, तस्मात् कृष्ण शब्दः उच्चरितः। यदि उच्चरितश्चेत् कृष्ण शब्दः तर्हि तादृशेन उच्चरितेन कृष्ण शब्देन नैयत्तेन भासमानः अर्थः कः? कृष्ण कृष्णत्वं, कृष्णः कश्चन द्रव्यं, किमपि द्रव्यं, कृष्णत्वं जातिः, एवञ्च पुंस्त्वं। यदि वासुदेवः कृष्ण शब्दस्य अर्थः तर्हि पुंस्त्वं,
तरी कृष्ण कृष्णत्व पुंस्त्व एवं भूतः अर्थः तावद नय्यत्तेन भासमानः। यदा यदा अस्माभिः कृष्ण शब्दस्य उच्चारणं क्रियते या एवं उच्चरितः कृष्ण शब्दः यदा यदा भवति यस्मिन् यस्मिन् काले भवति तदा सर्वत्रापि कृष्ण कृष्णत्व पुंस्त्व रूपस्य अर्थ उपस्थितिः नय्यत्तेन भवति। न क्वचिदपि पुंस्त्वं कृष्ण उच्चरितं कृष्ण रूपं प्रातिपदिकं व्यभिचरति परित्यजति न वा कृष्ण कृष्णत्वं वा उच्चरितं कृष्ण शब्दं परित्यजति। अतः सर्वथा अव्यभिचरितः अर्थः नय्यत्तेन भासमानः कृष्ण शब्देन भासमानः अर्थः कृष्ण कृष्णत्वं पुंस्त्वं च तस्मात् प्रातिपदिकार्थः। तादृशे प्रातिपदिकार्थे प्रथमा आगच्छति तस्मात् कृष्णः इति रूपं भवति। एवञ्च श्रीः श्री स्त्रीत्वं स्त्रीत्वं च इति अर्थः उच्चरितेन श्री शब्देन नय्यत्तेन भाषते अतः प्रथमा आगच्छति श्रीः। ज्ञानम ज्ञानम इति ज्ञायते इति ज्ञानम भावे लुट् प्रत्ययः तरी ज्ञान शब्देन सर्वत्र ज्ञान ज्ञानत्वं नपुंसकत्वं च नय्यत्तेन आगच्छति। अतः नय्यत्तेन ज्ञान ज्ञानत्व नपुंसकत्व रूपे अर्थे प्रथमा सिद्धा प्रातिपदिकार्थ मात्रे इति वाक्येन प्रथमा सिद्धा तस्मात् प्रातिपदिकार्थ मात्रे इति वाक्यस्य उदाहरणानि कृष्णः श्रीः ज्ञानम् इति लिंगस्थले नियत लिंगस्थले एतानि उदाहरणानि। एवञ्च आव्ययेषु यत्र लिङ्गं न भवति उच्चैः नीचैः उच्चैः शब्देन उच्चैस्तु उच्चैः एवं भूतस्य अर्थस्य नय्यत्तेन उच्चैः शब्देन भानम्। नीचैस्तु नीचैः एवं भूतस्य अर्थस्य प्रतीतिः नीचैः शब्देन उच्चरितेन सर्वत्र प्रतीतिः न क्वचित् अयम् अर्थः व्यभिचरितः। अतः नीचैः शब्दात् प्रथमा नीचैः उच्चैः शब्दाश्च प्रथमा उच्चैः। अतएव अव्ययादीनाम् एवं नियत लिंगानां प्रथमायाः उदाहरणानि भवन्ति। नियत लिंगकाः शब्दाः एवञ्च अव्ययभूताः शब्दाः प्रथमायाः उदाहरणानि भवन्ति। यथा दीक्षितेन उक्तं कृष्णः श्रीज्ञानम् उच्चैः नीचैः इति। यस्य लक्षणं कृतं नागेशेन यस्मिन् उच्चरिते प्रातिपदिके यस्यार्थस्य नियमेन उपस्थितिः सः प्रातिपदिकार्थः इति नागेशेन एवं भूतः अर्थः नियतोपस्थितः इत्यस्य शब्दस्य नागेशेन अर्थः कृतः। किन्तु नागेशः अग्रे कथयति विचारः कर्तव्यः यत् एकः शब्दः गौर्बाहिकः सिंहो माळवकः। गौर्बाहिकः इत्यत्र गौः इति सुबन्तेन शब्देन पदार्थद्वयस्य प्रतीतिः अर्थद्वयस्य प्रतीतिः। गोत्व विशिष्टः गोपदार्थः गोत्व विशिष्ट बाहिकश्च। तर्हि गोत्व विशिष्ट बाहिकाद्यर्थस्य सर्वत्र गो शब्देन नय्यत्तेन भासमानत्वं नास्ति। नहि गो शब्दात् सर्वत्र गोत्व विशिष्ट बाहिकः नय्यत्तेन भासते। यदि नय्यत्तेन न भासते तर्हि यदा गो शब्दः लाक्षणिकः गो शब्दः तदा लक्षणया जायमानः यः अर्थः गोत्व विशिष्ट बाहिकः बाहिके गोत्वम् आरोप्य गोत्वमेव प्रवृत्ति निमित्तम् अर्थस्य यत्र गोत्वं तेन गोत्वेन तद्विशिष्टस्य अर्थस्य प्रतीतिः। अयं घटः घटेव कथं घटत्वात् बाहिके बाहिकत्वं न गोत्वं तर्हि गोशब्दस्य गोशब्देन तस्यैव अर्थस्य प्रतीतिः यस्मिन् द्रव्ये गोत्वं तिष्ठति। यदि बाहिके द्रव्ये गोत्वं नास्ति तर्हि गोत्वाभावात् गोशब्दात् कथं बाहिकस्य प्रतीतिः। अतएव सादृश्यात् जाड्यमान्द्यादि गुणवशात् बाहिके गोत्वम् आरोप्य बाहिकः अपि गोत्ववान् यथा कश्चित् गौः गोत्ववान् तथैव बाहिकोऽपि गोत्ववान्। अतः गोत्वानुसंगो स्वयमेव भर्तृहरिः कथयति। अतः गोत्वानुसंगो अनुसंगवशात् गो शब्देन
गोत्व विशिष्ट बाहिकाद्यर्थस्यापि प्रतीतिः भवति, किंतु गोत्व विशिष्ट बाहिकाद्यर्थः तेन भासमानः। यदा यदा अस्माभिः गो शब्दस्य उच्चारणं क्रियते, यदा यदा वा उच्चरितः गो शब्दो भवति, तदा तेन उच्चरितेन गो शब्देन गोत्वविशिष्टबाहिकाद्यर्थस्य नैयत्येन प्रतीतिः न भवति। अतः नैयत्येन अयमर्थः भासमानो नास्ति। अतः अप्रातिपदिकार्थतया अत्र प्रथमा कथम आगमिष्यति? तस्मात् गौरबाहिकः इति वाक्यं कथम भविष्यति? सिंहो माणवकः इति वाक्यं कथम भविष्यति? एतत् सर्वं पूर्वपक्षं मनसि कृत्य नागेशभट्टः इदानीं शेखरे उत्तरं ददाति। शेखरे प्रश्नाः नैव सन्ति, केवलम् उत्तराणि लिखितानि सन्ति। उत्तरं दृष्ट्वा अस्य उत्तरस्य प्रश्नः कः? यदि प्रश्नस्माभिः ज्ञायते तदा उत्तरं तु अत्र लिखितमेव। अतएव नागेशः कथयति अन्वयानुपत्तिपूर्विका लक्षणा पदे एव प्रत्योत्पत्ति सर्वत्र शक्यार्थे एव शक्यतावच्छेद का आरोप एव लक्षणा, तस्माद् न लक्ष्या संग्रहो अत्र दोषः इति उत्तरम। न दोषः, तस्माद् दोषः कश्चित् आसीत्, यस्य दोषस्य निराकरणाय नागेशात्र कथयति न दोषः। कः दोषः आसीत्? दोषः आसीत्, दोषः मया उपस्थापितः, सिंहो माणवकः। सिंह शब्देन अत्यंत शौर्यत्वेन शौर्यवशात् क्रूरतावशात् माणवके सिंहत्वम् आरोप्य सिंह शब्देन माणवकाद्यर्थस्य या प्रतीतिः भवति, यस्य अर्थस्य उपस्थापनं भवति, सः अर्थः नैयत्येन उच्चरितेन सिंह शब्देन नैव भासते। गौरबाहिकः गो शब्देन बाहिकाद्यर्थस्य या उपस्थितिः भवति, सः अर्थः नैयत्येन उच्चरितेन गो शब्देन नैव भासते। अतः प्रातिपदिकार्थत्वाभावात् तत्र प्रथमा न स्यात्, गौरबाहिकः इति वाक्यं न स्यात्, सिंहो माणवकः इति वाक्यं न स्यात् प्रथमायाः अभावात्। अतः लक्ष्यासंग्रहः इति दोषः आसीत्, यस्य दोषस्य निराकरणाय नागेशभट्टः कथयति अन्वयानुपपत्तिपूर्विका लक्षणा। लक्षणायाम् अन्वयानुपपत्ति प्रतिसंधानम् आदौ भवति। अन्वयानुपपत्ति प्रतिसंधानम् अन्वया अनुपपत्ति तात्पर्यानुपत्तिश्च इति अनुपपत्तिद्वयं तावत् अंगीक्रियते। मुख्यार्थवादो द्विधा अन्वयानुपपत्तिरूपः तात्पर्यानुपत्तिरूपः। तर्हि लक्षणायां बीजं यद् वर्तते अन्वयानुपपत्तिः इति लक्षणायां बीजम् अन्वयस्य अनुपपत्तिः। यद्यपि इदं बीजं सार्वत्रिकं नास्ति, किन्तु यत्र कुत्रापि इदं बीजं वर्तते या अंगीकृतं वर्तते वा, सिंहो माणवकः गौरबाहिकः इत्यत्र अन्वयानुपपत्तिः वर्तते। गौः इत्याकारकस्य नामार्थस्य सुबन्तार्थस्य वा बाहिक इत्याकारकस्य नामार्थस्य परस्परम् अभेदेन अन्वयः अनुपपन्नः। गौः बाहिकः न संभवति, गौर अभिन्नः बाहिकः इति वक्तुम् अशक्यं, सिंहाभिन्नो माणवकः इति वक्तुम् अशक्यं। सिंहस्तु कश्चन चतुष्पाद विशिष्ट प्राणी, माणवकः मनुष्यः। गौः इति चतुष्पाद विशिष्टः कश्चन प्राणी, बाहिकस्तावत् तत्संरक्षकः संवाहकः रक्षकः सेवकः कश्चन पुरुषः। तर्हि पशुपुरुषयोर्मध्ये कथम भेदान्वयः बाधः? तर्हि गौः अभिन्नः बाहिकः इति वक्तुम् अशक्यते। अतः अन्वयस्य इदानीम् अनुपपत्तिः बाधः, अनुपपत्तिर्नाम बाधः। बाधस्य प्रतिसंधानं यदा अस्माभिः क्रियते तदा लक्षणायाः अवसरः। इदानीम् अन्वयानुपत्तेः प्रतिसंधानं मया अनुष्ठीयते, तस्मात् इदानीं लक्षणा प्रसंगः। यदि अन्वयानुपत्ति प्रतिसंधानं न भवेत् तदा लक्षणा न भविष्यति। काकेभ्यो दधिरक्षताम् इत्यत्र अन्वयस्य अनुपपत्तिः नास्ति। अन्वयः उपपन्नः, किन्तु तात्पर्यं तादृशं नास्ति। वाक्येन यत् शक्त्या यद् बुध्यते, वाक्शक्त्या यद् बुध्यते तादृशं तात्पर्यं वक्तुः नास्ति। तत्र तात्पर्यानुपपत्ति प्रतिसंधानं तत्र वर्तते, तस्मात् तत्र लक्षणा। तर्हि अन्वयानुपपत्ति प्रतिसंधान पूर्विका लक्षणा कुत्र कर्तव्या इति विचारः नागेशेन क्रियते, येन प्रथमा सिद्धा स्यात्।
अन्वयानुपत्ति पूर्विका लक्षणा कुत्र भवति तदा नागेशः कथयति पदे। पदे लक्षणा इति एकेषां मतं, प्रातिपदिके लक्षणा इति अन्येषां मतम्, अत्रापि मतद्वयम्। तर्हि पदे लक्षणा इति मतमाधारीकृत्य उत्तरं ददाति नागेशः। नागेशेनैव कुत्रचित् उक्तं परिभाषेन्दुशेखरे गौणमुख्यार्थ विचार प्रसंगे प्रातिपदिके लक्षणा तात्पर्यवशात्, किन्तु अत्र कथयति पदे लक्षणा, तत्र समन्वय अस्माभिः करिष्यते। इदानीं श्रोतव्यम्। तर्हि अन्वयानुपत्ति प्रतिसंधान पूर्विका लक्षणा पदे, विभक्ति प्रथमा कुत्र कर्तव्या भवति? प्रातिपदिके। प्रातिपदिकेन यदा प्रातिपदिकम् अस्माभिः उच्चारितं तादृशेन उच्चरितेन प्रातिपदिकेन यः शक्त्या अर्थः आगच्छति सिंह सिंहत्व रूप पुंस्तरूपार्थः, गो तो गो एवं पुंस्तरूपार्थः, सः अर्थः शक्यार्थः नैयत्तेन भासते। तत्र प्रथमोत्पत्तेः प्राक् लक्षणायाः प्रसंगः एव नासीत्। लक्षणायाः प्रसंगः कदा भवति? यदा सुबन्तं पदं सिद्धं भवति। सुबन्तेन पदेन उपस्थापितस्य अर्थस्य अन्येन सुबन्तेन सुबन्तान्तरेण पदेन उपस्थापितार्थेन साकम् अन्वयः अन्वयः अनुपन्नो भविष्यति। किन्तु इदानीं पदसंस्कारपक्षे गो इत्याकारकं प्रातिपदिकम् उच्चारितम्, उच्चारणानन्तरं गोत्व गो एवं पुंस्तरूपस्य अर्थस्य नैयत्तेन भानं, तादृशं शक्यार्थम् आदाय आदौ प्रथमा क्रियते। यदि प्रथमा जाता सिंहः गौः इत्याकारकं पदं सिद्धं, पद सिद्ध्यनन्तरं पदान्तरेण साकं तावत् योजना क्रियते, बाहिकः माळवकेन साकं। यदा योजना क्रियते तदा वाक्यम् आगच्छति। यदि पद समुदायः आगच्छति तदा अन्वयस्य अनुपत्तिः, किन्तु यदा प्रातिपदिकं भवति तदा अन्वयानुपत्ति प्रतिसंधानमेव नास्ति। अन्वयानुपत्ति प्रतिसंधानं तु वाक्ये भविष्यति। अब वाक्यं तदैव भविष्यति यदा पदानां समुदायो भविष्यति। अतः अत्र प्रथमा उत्पत्ति काले तत्र अन्वयानुपत्ति प्रतिसंधानं नास्ति, तस्मात् तत्र लक्षणा नास्ति, लक्षणायाः बीजं नास्ति। अतः तत्र शक्यार्थम् आदाय तत्र प्रथमा करिष्यते। शक्यार्थस्तु नैयत्तेन भासते। अतः तादृशं शक्यार्थम् आदाय प्रथमोत्पत्ति स्वीकर्तव्या। प्रथमा विभक्ति उत्पत्त्यनन्तरं सुबन्ते पदे जाते सुबन्तार्थस्य अन्येन सुबन्तार्थेन साकम् अन्वयः अनुपपन्ना, तदनन्तरं लक्षणायाः प्रसंगः इति अन्या कथा। प्रथमा तो सिद्धा, जात संस्कारो न निवर्तते, पुनः प्रथमायाः निवृत्ति न भविष्यति। भवतु नाम अनैयत्तेन भासमानस्य अन्यस्य अर्थस्य प्रतीयमानस्य सत्त्वेपि। अतएव नागेश भट्टः कथयति अन्वयानुपत्ति पूर्विका लक्षणा पदे एव प्रथमोत्पत्ति शक्यार्थे, तस्मात् न लक्ष्यस्य असंग्रहः। शक्यार्थम समानं शक्यार्थम आधारीकृत्य तत्र प्रथमा भवति, जात संस्कारो न निवर्तते इति धिया प्रथमायाः निवृत्तिः न भविष्यति। प्रथमा तो सिद्धा, लक्षणायाः अवसरः पश्चात्। अतः गौरवाहीकः सिंहो माणवकः इति वाक्यानि सिद्धानि जातानि नीतोपस्थित प्रातिपदिकार्थ स्वीकारे तेषु तेषु वाक्येषु प्रथमानुत्पत्ति रूपः दोषः नास्ति। किंच अग्रे नागेशः किं कथयति भवन्तः इदानीम् अवलोकयन्तु। सक्तावच्छेदका आरोप एव च लक्षणा इति अपरं वाक्यम्। सावधानेन पंक्तिः श्रोतव्या। अन्वयानुपत्ति पूर्विका लक्षणा प्रथमोत्प्रत्ययोत्पत्तिः सर्वत्र शक्यार्थे एव सक्तावच्छेदका आरोप एव च लक्षणा इति कथनस्य को उपयोगः। यदि पदे लक्षणा प्रथमोत्पत्तिः प्रातिपदिके तदा दोषः एव नास्ति, तर्हि सक्तावच्छेदका आरोप एव च लक्षणा इति वाक्यकथनस्य कः अवसरः? किमर्थं? तर्हि इदानीं स्वकीय संप्रदायानुभूतं नागेशानुमतं लक्षणा स्वरूपम उपस्थापितं वर्तते। नागेशः न केवलं
सिंहो माणवकः गौर्वाहिकः इत्यादिषु वाक्येषु प्रथमोत्पत्तिं साधयति नागेशः अपितु स्वकीय मतानुरूपं लक्षणाया यत् स्वरूपं तत्स्वरूपमपि उपस्थापयति तदर्थमेव लिखितम् इदं वाक्यं सक्तावच्छेदका आरोप एव च लक्षणा अस्माकं मते अस्ति। यतो हि प्राचीनैः लक्षणायाः किमपि स्वरूपं नैव निगदितम् अतएव लक्षणाया स्वरूपं नागेशः अस्मिन् स्वकीय संदर्भे लिखति। यतो हि प्राचीनानां ग्रन्थेषु तत्र शक्ति निरूपण प्रकरणं वर्तते भूषणादि ग्रन्थे लक्षणायाः निरूपण प्रकरणं नास्ति। लक्षणायाः विचारः तैः न कृतः नागेशः एव करोति इदानीं लक्षणायाः विचारम्। तस् अतएव एतन्मते लक्षणायाः स्वरूपं किं तन्मतम् उपस्थापित। अन्यथा कश्चन कथयिष्यति वैयाकरणानां निकाये लक्षणायाः प्रसंगेव न कुत्रचित् आगतः तर्हि कथमुच्यते यत्र लक्षणा लक्षणान्वयानुपत्तिपूर्विका। अतएव नागेशः कथयति लक्षणा अस्माभिः अङ्गीक्रियते मन्मते लक्षणा एतादृशी लक्षणा स्वीकर्तॄणां मतेपि प्रथमोत्पत्तौ न दोषः। अतएव सक्ता उच्छेदका आरोपेव च लक्षणा इति। तस्मात् लक्षणाया स्वरूप प्रदर्शन पुरस्सरम गौरवाहिकः इत्यादिषु वाक्येषु प्रथमोत्पत्ति साधनम नागेशेन कृतं न कुत्रचित् लक्ष्याणाम् असंग्रहः न दोषः इति पंक्तेराशय। किंच कैश्चित् विद्वद्भिः एवमपि प्रतिपाद्यते कदाचित् गुरुणा निर्दिष्टः। अस्माकं गुरवः परम विद्वांसः ये भवन्ति स्म ते किं प्रतिपादयन्ति। कदाचित् तैरुक्तं यत् सक्तावच्छेदका आरोप एव च लक्षणा इति चकारः वर्तते। चकारेण इदं समाधानान्तरं गौरवाहिकः इत्यत्र एकं समाधानम् अन्वयानुपत्तिपूर्विका लक्षणा पदे एव प्रथमोत्पत्तिः शक्यार्थे तस्मात् न दोषः इति एकं समाधानम्। किंच सक्तावच्छेदका एव आरोप एव लक्षणा इति अपरं समाधानम्। इति समाधानाय समाधानान्तरं बोधयितुं नागेशभट्टश्चकार पदम् इदानीं तावद् प्रयुङ्क्ते चकार। तर्हि चकारस्य प्रयोगः स्वातन्त्र्येण तेन कृतः। अतः चकारेण समाधानान्तरम् इदानीं निश्चीयते तच्च समाधानान्तरं किम्। तदा समाधानान्तरं गुरुभिः तावदेव मुक्तं यत् प्रातिपदिकेऽपि लक्षणा स्यात् तदा नक्षति तदर्थम् एतत् समाधानं दत्तं। यतो हि लक्षणायाः पक्षे तत्र पक्षद्वयं पदे लक्षणा प्रातिपदिके वा लक्षणा। तर्हि पदे लक्षणा इति पदम् इति मतमाधारीकृत्य नागेशभट्टेन समाधानं दत्तं। प्रातिपदिके लक्षणा इति मतमाधारीकृत्य इदानीं समाधानान्तरं करोति। यदि सक्तावच्छेदका आरोपे एव लक्षणा अस्माकं मते तत्रापि न दोषः। प्रातिपदिकेऽपि लक्षणा स्यात् तदा क्षतिर्नास्ति। कथं गौरवाहिकः इत्यत्र वाक्यं नास्ति। पदसंस्कारपक्षे गो इत्याकारकं प्रातिपदिकम् उच्चरितं किन्तु वक्तुस्तात्पर्यं गोपदेन गोत्वविशिष्ट गोपदार्थस्य बोधने उच्चारणं नास्ति वक्तुः। अपि तु गोत्वविशिष्टबाहिक बोधस्य बाहिकरूपस्य अर्थस्य बोधे एव वक्तुस्ता उच्चारणमासीत् तात्पर्यमासीत्। अतएव नागेशभट्टेन गौणमुख्यार्थविचारप्रसङ्गे तत्र प्रातिपदिके लक्षणा इत्यपि मतम् उपस्थापितम्। अतः तादृशमपि मतमासीत् तन्मतं बोधयितुमत्र चकारम् इत्याकारकं पदं प्रयुक्तं तेन। तर्हि यदि प्रातिपदिके लक्षणा तर्हि गो इत्याकारकं यत् प्रातिपदिकं तत् प्रातिपदिकम् इदानीं लाक्षणिकं। तर्हि लाक्षणिकं तर्हि लक्ष्यः कः। गो प्रातिपदिकेन किं लक्ष्यते। वक्तुस्तात्पर्यवशात् गोत्वविशिष्टबाहिकः लक्ष्यते। अन्वयानुपत्तिः अत्र न देया वक्तुस्तात्पर्यवशात् तात्पर्यानुपत्तिः। तर्हि वक्तुस्तात्पर्यमासीत् यद् गोपदं गोत्वविशिष्टं बाहिकं बोधयतु। तादृशं तात्पर्यम् उररीकृत्य तत्तात्पर्यानुपपत्तिभिया गोपदस्य गोत्वविशिष्ट बाहिके तावद् लक्षणा क्रियते। तर्हि बाहिक्याद्यर्थस्य इदानीं गोत्वेन तावत् प्रतीतं वर्तते। यथा गोत्वेन सर्वेपि गावाः अनुगता भवन्ति तथैव गोत्वेन बाहिक्याद्यर्थाः तावद् नैयत्तेन भासमानाः भविष्यन्ति अनुगताः भविष्यन्ति। तस्मात्
प्रातिपदिकार्थे सोपि प्रातिपदिकार्थः गोत्व विशिष्टवाहिकाद्यर्थस्य तात्पर्यवशात् गो सदृशे सदृश रूपस्य अर्थस्य नैयत्येन सर्वत्र भासमानत्वात् वक्तुस्तात्पर्यवशात् सिंह सदृशः अर्थः सर्वत्र नैयत्येन वक्तुस्तात्पर्यवशात् भासते अतः सोपि अर्थः नैयत्यभूतः नियतः अर्थः तादृशम् अर्थं प्रातिपदिकार्थतया अंगीकृत्य तत्र प्रथमा प्रातिपदिके लक्षणा इत्यस्मिन् पक्षेपि भविष्यति यतो हि सक्तावच्छेदका आरोपः लक्षणा अस्माभिः अंगीक्रियते आरोप लक्षणा अस्माकं मतम संबंधः लक्षणा अन्येषां मतम् यदि संबंध लक्षणा स्यात् तदा तत्र प्रातिपदिके तत्र लक्षणा भवितुर्नार्हति क्योंकि संबंध कथम संबंधस्य प्रतीति ही परांतरेण साकं यदा संबंधः तदैव भविष्यति या लक्ष्यस्य उपस्थितिः यदा भविष्यति तदैव भविष्यति अतः अत्र संबंध लक्षणा नास्ति सक्तावच्छेद का आरोप तस्मात् सक्तावच्छेद का आरोप कथनेन शक्यार्थातिरिक्तः सः अन्य अर्थः नास्ति सोपि शक्यार्थः यतो हि सक्तावच्छेदक आरोपस्य सत्वात् सक्तावच्छेदकस्य गोत्वस्य तत्र सत्वात् तो सक्तावच्छेदकं यत्र कुत्रापि तिष्ठति सोपि अर्थः शक्यार्थ तुल्यः यस्य व्यवहारः लक्ष्यतया अतः सोपि नैयत्येन भासमानः एतावता प्रातिपदिकार्थ कुक्षि प्रविष्टः प्रातिपदिकार्थया तत्रापि प्रथमा भविष्यति इति प्रातिपदिके लक्षणा इति आधारीकृत समाधानं पदे लक्षणा इति आधारीकृत प्रथमं समाधानम् इति आचार्याणां गुरुचरणानां एतादृशं आसीत् एवञ्च तत्र नागेशभट्टेन विचारितम् अन्वयानुपूर्विका लक्षणा पदेव प्रथमोत्पत्ति ही शक्यार्थे एव सक्तावच्छेद का आरोप एव च लक्षणा न तत् असंग्रह लक्ष्यासंग्रहो दोषः सर्वेषां लक्ष्याणां संग्रहः यस्मिन् प्रातिपदिके उच्चारिते यस्यार्थस्य नियमेन प्रतीतिः एतादृशे लक्षणे भविष्यति कुत्रचित् क्षतिर्नास्ति अग्रे एवं विचारः कर्तव्यः प्रातिपदिकार्थ मात्रे प्रथमा एतद् विचारानन्तरं मूलग्रन्थे प्रातिपदिकार्थ मात्रे प्रथमा कृष्ण श्री ज्ञानम सिंहो माणवकः गौरवाहिकः सर्वत्रापि प्रातिपदिकार्थे मात्रे प्रथमा नीतोपस्थित का प्रातिपदिकार्थ एवं सिद्धांते कुत्रचित् दोषः नास्ति तत्र सूत्रे लिंगग्रहणं किमर्थम् अग्रे विचारयति लिंगग्रहणं किमर्थं सूत्रे कृतं भवद्भिरुक्तमेव अत्र लिंगग्रहण सामर्थ्यात् नीतोपस्थितकः प्रातिपदिकार्थः यम अर्थम प्रातिपदिकम न व्यभिचरति असौ अर्थः प्रातिपदिकार्थः कैयटेन उक्तं तादृशम् अर्थम् आधारीकृत्य तत्र इदानीं विचारः क्रियते तट शब्देन किमपि लिंगम नैयत्येन न भाषते यतो हि तटन्त्रिषु इति कोशात् तटन्त्रिषु इति कोशात् इति कोश महिम्ना तट शब्दस्य त्रिषु लिंगेषु शक्तिः तर्हि शक्त्या यौगपद्येन तत्र लिंगानाम् उपस्थितिः नास्ति यदि विसर्ग समभिव्यहारः तदा तट शब्देन केवलं पुंस्त्वं भाषते गीप द्योतकत्वेन समभिव्यहारः तदा तट शब्देन केवलं स्त्रीत्वं भाषते तर्हि तट उच्चरितेन तट शब्देन स्त्रीत्व पुंस्त्व नपुंसकत्व भूतस्य लिंगस्य नैयत्येन प्रतीतिः कुत्रापि नास्ति आम समभिव्यहारेण तट शब्देन केवलं नपुंसकत्वं भाषते अतः तट शब्देन लिंग विशेषस्य कस्यचित् लिंगस्य नैयत्येन भासमानत्वाभावात् तत्र तट तटत्वस्य प्रातिपदिकार्थत्वेपि लिंगम तावत् प्रातिपदिकार्थः नास्ति यदि लिंगम प्रातिपदिकार्थः नास्ति नैयत्येन भासमानत्वाभावात् तरी नैयत्येन भासमानत्वाभावात् लिंगस्य आधिक्ये मात्र शब्देन आधिक्यस्य व्यावृत्तिः तरी प्रातिपदिकार्थ मात्रे प्रथमा तटः तटी तटम इत्यादौ न सिद्धा यतो हि उच्चरिते तट शब्दे लिंगम नैयत्येन न भासते लिंगाधिक्यम भासते प्रातिपदिकार्थ मात्रेति वाक्येन मात्र पदेन लिंगस्य व्यावृत्तिः यतो हि प्रातिपदिकार्थ सत्वे सति प्रातिपदिकार्थेतरा अभावत्वमेव प्रातिपदिकार्थ मात्रत्वम् यत्र केवलं प्रातिपदिकार्थः भासते प्रातिपदिकार्थेतरा कश्चिदपि अर्थः न भासते तदा प्रातिपदिकार्थ मात्रे प्रथमा इति वाक्येन प्रथमा सिद्धा भवति तट शब्दे तट तटत्वम् इति नैयत्येन प्रातिपदिकार्थतया भासते तट तटत्व रूपार्थः लिंगम नैयत्येन न भासते अतः लिंगस्य
अधिकम तावद भानम भवति अतः मात्र शब्देन व्यावृत्या प्रातिपदिकार्थ मात्रे इति वाक्येन प्रथमा न सिद्धा तदर्थम सूत्रे लिंग ग्रहणं कृतम। लिंग ग्रहणं व्यर्थीभू कृतम तद लिंग ग्रहण सामर्थ्यात् किम सिद्धम भवति विचारयन्तु। लिंग ग्रहण सामर्थ्यात् किम आगच्छति कीदृशी विचार शैली आचार्याणां। लिंग ग्रहण सामर्थ्यात् दीक्षितः कथयति लिंगाधिक्यम सोढव्यम। यदि प्रातिपदिकार्थापेक्षया केवलम लिंग ग्रहण सामर्थ्यात् केवलम लिंग मात्रम अधिकम भासते तदा प्रातिपदिकार्थ मात्रे प्रथमा भविष्यति लिंग ग्रहण सामर्थ्यात् लिंगाधिक्यम अस्माभिः सह्यते। तर्हि तटः इति तट शब्देन लिंगाधिक्यम अस्माभिः सोढव्यम लिंग ग्रहण सामर्थ्यात् तस्मात् न क्षति। अतएव कथयति लिंग मात्राधिक्ये तत्र आदिपदम तावद दत्तम वर्तते। लिंग मात्राद्याधिक्ये आदिपदस्य उपादानस्य कोपयोगः। तर्हि आदिपदोपादान प्रसंगे बालमनोरमा प्रभृतय टीकाकाराः वदन्ति एवं रूप एवं क्रमेण अन्यत्र अन्यस्यापि अर्थः परिमाण मात्रा परिमाणाधिक्ये वचना तर्हि एवं न तावत् शोभते। अतः आदिपदोपादानस्य तत्र आवश्यकता नासीत्। केवलं लिंगाधिक्ये अग्रे परिमाणाधिक्ये इति प्रथमा न भवति शैली भिन्ना। लिंगाधिक्ये लिंग ग्रहण सामर्थ्यात् लिंगाधिक्ये प्रातिपदिकार्थे मात्रे प्रथमा प्रातिपदिकार्थे प्रथमा किंतु परिमाण ग्रहण सामर्थ्यात् परिमाणाधिक्ये प्रातिपदिकार्थे प्रथमा इति दीक्षितः नैव अंगीकरोति। कथम एवं क्रमेण अर्थः आदिना भविष्यति। अतः केवलम लिंग ग्रहण विचार प्रसंगे दीक्षितस्य शैली भिन्ना परिमाण ग्रहण विचार प्रसंगे दीक्षितस्य शैली भिन्ना। परिमाण ग्रहण विचार प्रसंगे तत्र दीक्षितः कथयति परिमाण ग्रहण सामर्थ्यात् परिमाणस्य आधिक्यं न सोढव्यम् अपितु परिमाण ग्रहण सामर्थ्यात् परिमाण मात्रे प्रथमा कर्तव्या। अन्यथा प्रातिपदिकार्थे चेत् प्रथमा परिमाण ग्रहण सामर्थ्यात् स्यात् अनयत्तेन भासमानस्यापि परिमाणस्य प्रवृत्ति निमित्त भिन्नस्यापि परिमाणस्य अधिकस्य सत्त्वे यदि प्रथमा प्रातिपदिकार्थे अस्माभिः अंगीकरिष्यते तदा द्रोणो व्रीहीति वाक्ये अभेदान्वयः न स्यात् अभेदान्वयः स्यात् तत्र परिच्छेद परिच्छेदक भाव रूपः अन्वयः न स्यात्। अतः अग्रे आगमिष्यति। इदानीं लिंगग्रहण सामर्थ्यात् लिंगाधिक्ये प्रथमा सोढव्या भवति। यदि लिंग मात्राधिक्ये केवलं लिंगस्यैव आधिक्यं सोढव्यं तर्हि तटः तटी तटम् इत्यत्र प्रथमा सिद्धा। अतएव स्वयमेव मनोरमा स्वयमेव शेखर ग्रंथे नागेशः वदति लिंगस्यैव आधिक्ये इति क्रमेण अर्थः इति नागेशः। यतो हि नागेशस्य शैली भिन्ना। नागेशः आदिपदं स्वमते योजयति। लिंगस्यैव आधिक्ये तथैव परिमाणस्यैव आधिक्ये वचने नहीं परिमाणस्यैव आधिक्ये। तो लिंगस्यैव आधिक्ये यथा प्रातिपदिकार्थे प्रथमा तेन क्रमेणैव अग्रे परिमाणस्य आधिक्येपि प्रवृत्ति निमित्त तदाश्रयीभूतस्य प्रातिपदिकार्थस्य सत्त्वेपि परिमाण ग्रहण सामर्थ्यात् प्रातिपदिकार्थे प्रथमा इति क्रमेण अर्थः नागेशेन लिंग मात्राधिक्यस्य इत्यस्याः पंक्तेः आशयः प्रकटीकृतः। शृणु लिंगस्यैव आधिक्ये इति क्रमेण अर्थः क्रम शब्दस्य उपादानं कृतम् अर्थात यादृशः अर्थः अत्र वर्तते तादृशः अर्थः क्रमेण अग्रेपि भविष्यति। अग्रे इत्यस्य परिमाण विचार परिमाणार्थं विचार प्रसंगे। तर्हि नागेशः कथयति यद्यपि अग्रे आगच्छति लिंगस्यैव आधिक्ये इति क्रमेण अर्थः। नागेशः अग्रे कथयति यद्यपि विशेष विशेषण भावोप्यधिको भासते यद्यपि तथापि तस्य वाक्यार्थत्वेन बहिरंगतया न स्वार्थ मात्र प्रवृत्ति निमित्तक प्रथम प्रवृत्त संस्कार बाधकत्वमिति बोध्यम। दोषः कुत्र अस्ति किमर्थम एवं वदति। नागेशः कथयति लिंगमात्रस्य आधिक्ये प्रथमा सिद्धा इति सत्यं तटः तटी तटमिति प्राचीनानां मते उदाहरणम् आगतम् इति सत्यं किन्तु एकं वाक्यमस्ति वीरः पुरुषः नीलो घटः। तर्हि वीरः पुरुषः इत्यत्र वीरपदेन पुरुषपदेन च
न केवलम वीर वीरत्वम पुंस्त्वम पुरुष पुरुष पुरुषः पुरुषत्वम पुंस्त्वं च भासते अपितु अनयोर मध्ये उभयोः पदार्थयोर मध्ये विशेष विशेषण भावोपि भासते। यदि विशेष विशेषण भावः भासते तर्हि विशेष विशेषण भावः तावद् नैयत्येन न भासमानः। यदि पुरुष पद सन्निधानं नास्ति वीर पदस्य सन्निधानं पुरुषेण साकं नास्ति तदा विशेष विशेषण भावः न भासते। अतः नीलस्य घटे घटपद सन्निधाना भावे विशेष विशेषण भावः तत्र न भासते। घटस्यापि नीलपद सन्निधाना भावे घटेर न विशेष विशेषण भावः भासते। किंतु यदा उभयोः पदयोः सन्निधानं तदा नीलेनापि विशेष विशेषण भावस्य प्रतीतिः घटेनापि। तर्हि नीलो घटः इत्येतद् वाक्य घटक नील घट इत्याकारकेन शब्देन विशेष विशेषण भावस्यापि अधिकस्य प्रतीतिः दृश्यते सा च प्रतीतिः नैयत्येन नास्ति। विशेष विशेषण भाव रूपस्य अर्थस्य नैयत्येन तावत् प्रतीतिः नैयत्येन भासमानता तावत् नास्ति। अतः विशेष विशेषण भावस्य आधिक्यस्य सत्वात् लिंगातिरिक्तस्य अर्थस्य सत्वात् तत्र नीले घटे वीरे पुरुषे च प्रथमा कथम आगे गमिष्यति इति मनसि प्रश्नः आगतः आसीत्। जस्य प्रश्नस्य उत्तरम् इदानीं दीयते। सः कथयति नीलो घटः इत्यत्र यः विशेष विशेषण भावः आगतः सः विशेष विशेषण भावः वाक्यार्थः। वाक्यार्थः प्रथम प्रवृत्त संस्कारस्य निवर्तको नास्ति। प्रथम प्रवृत्त संस्कारः कः? प्रथमोत्पत्ति रूप प्रथमायाः उत्पत्ति रूपः संस्कारः। यदि यदा नीलस्य नील पदार्थस्य घट पदार्थेन साकं सम्बन्धः नासीत् नील इत्याकारकं प्रातिपदिकं भिन्नम् आसीत् घट इत्याकारकं प्रातिपदिकं तदतिरिक्तम् आसीत् तर्हि तत्प्रातिपदिके नील नीलत्व पुंस्तो घट घटत्व पुंस्तमादाय प्रथमा सिद्धा। प्रथमा सिद्ध्यनन्तरं सुबंत पद सिद्ध्यनन्तरं पदार्थस्य उपस्थितिः तदनन्तरं विशेष विशेषण भावः पश्चात् जायमानः विशेष विशेषण भावः बहिरंगः एवं प्रथमोपस्थित रूपः आदौ उपस्थितिभूतः यः प्रथमायाः उत्पत्तौ यः अर्थः कृष्ण नील नीलत्व पुंस्त रूपः अर्थः सः अर्थः अंतरंगः। तर्हि प्रथमोपस्थिततया नील नीलत्व पुंस्त रूपस्य अर्थस्य अंतरंगत्वेन पश्चात विशेष विशेषण भाव रूपस्य अधिकस्य अर्थस्य बहिरंगत्वेन पश्चादागच्छति। अतः बहिरंगत्वेन उपस्थितस्य विशेष विशेषण भाव रूपस्य वाक्यार्थस्य प्रथम प्रवृत्तः यः संस्कारः प्रथमायाः उत्पत्ति रूपः संस्कारः तस्य संस्कारस्य बाधकत्वं विशेष विशेषण भावस्य वाक्यार्थस्य नास्ति बहिरंगत्वात्। अतः आदौ अंतरंगतया प्रातिपदिकार्थं नैयत्येन भासमानं प्रातिपदिकार्थं अंगीकृत्य गृहीत्वा तत्र प्रथमा भवति। यदि प्रथमा आगता पश्चात् पदार्थान्तरेण साकं सुबन्तार्थेन साकं संसर्गः पश्चात् विशेष विशेषण भावः सः बहिरंगः सः विशेष विशेषण भावः प्रथमाया जातायाः प्रथमायाः निवर्तकः नास्ति। अतएव नागेश भट्टः लिखति द्रष्टव्यम् यद्यपि विशेष विशेषण भावः अधिको भासते कुत्र नीलो घटः वीरः पुरुषः इति वाक्ये तथापि तस्य वाक्यार्थत्वेन बहिरंगतया नीलो घटः इत्यपि इत्यस्मिन् वाक्ये वाक्यार्थः वाक्यार्थो नाम पदार्थ भिन्नः पदार्थ भिन्नः वाक्यार्थः संसर्ग रूपः विशेष विशेषण भाव रूपः। यह विशेष विशेषण भाव रूपः वाक्यार्थः सः वाक्यार्थः बहिरंगः। अतः बहिरंगत्वेन न स्वार्थ मात्र निमित्तक प्रथम प्रवृत्त स्वार्थ प्रातपदिकार्थ नील नीलत्व पुंस्त्वादिकम एवं भूतम यत् स्वार्थम वर्तते तादृशम स्वार्थ मात्र निमित्तक प्रथम प्रवृत्त संस्कार प्रथमायाः उत्पत्ति भूता यह संस्कार तत्संस्कार बाधकत्वम वाक्यार्थस्य नास्ति। अतः प्रथमा उत्पत्ति जाता पश्चात वाक्यार्थः सः वाक्यार्थः प्रथमायाः उत्पत्तेः निवर्तकः नास्ति। अतः नीलो घटः वीरः पुरुषः इत्यादिषु स्थलेषु कुत्रचित् दोषः नास्ति इति नागेश भट्टेन शेखरे एतावत्पर्यन्तं निरूपितं। तदनन्तरं लिंगमात्राधिक्ये इत्यस्य विचारानन्तरं
स्वः पुनः परिमाणमात्रे प्रथमा इत्यस्य वाक्यस्य विचारो भविष्यति। अहम अत्रैव एतावदुक्त्वा अत्रैव विरमामि। धन्यवादाः, नमस्काराः। एतावदेव उक्त्वा अहम विरमामि।